ज्ञानराजयोगसाधनकु श्रीवीरब्रह्मङ्गारि अष्टोत्तरशतनामावलि श्रीविराट्पदविख्यातं सिद्धानन्दप्रदायकं कालज्ञानप्रवक्तारं वीरब्रह्मगुरुं भजे ॐ श्रीब्रह्मङ्गारि अष्टोत्तरशतनामावली ॐ वीरब्रह्मेन्द्रस्वामिने नमः ॐ वीरनारायणाय नमः ॐ वीरभोगवसन्तावताराय नमः ॐ वीराग्रगण्याय नमः ॐ वीरेन्द्राय नमः ॐ वीरादिवीराय नमः ॐ वीतरागाय नमः ॐ वीराय नमः ॐ वीरासनाय नमः ॐ वीराचार्याय नमः वों वीरप्पयाचार्याय नमः ॐ विराड्रूपाय नमः वों विद्याविद्यातिरिक्ताय नमः ॐ विद्यासाराय नमः वियत्पञ्चकातीताय नमः वों विजितेन्द्रियाय नमः वों विवेकहृसङ्गाय नमः वों विराजितपदाय नमः वों विशुद्धभवनसदाशिवाय नमः वों विश्ववञ्जातीताय नमः वों विश्वरूपाय नमः ॐ विश्वोदराय नमः ॐ विश्वसाक्षिणे नमः ॐ विश्वेश्वराय नमः ॐ विश्वदृशे नमः ॐ विश्वप्रबोधाय नमः ॐ विश्वान्तकवासकाय नमः ॐ विश्वमूर्तये नमः ॐ विश्ववञ्जाय नमः ॐ विश्वदाभिरामाय नमः ॐ विश्वाकाय नमः ॐ विश्वोदयाय नमः ॐ विश्वज्ञाय नमः ॐ वशीकृतेन्द्रियाय नमः ॐ वितलगुल्फाय नमः ॐ विज्ञानभूमिकाकाराय नमः ॐ विस्तारितविधिप्रशस्ताय नमः ं विनुतसंवादाय नमः वों विकाराय नमः ॐ विनिद्राय नमः वों विराट्पतये नमः वं विहितकर्मायुताय नमः वों विदुषे नमः वों विनाशोत्पत्तिवर्जिताय नमः वों विदिविदुशङ्करसुताय नमः विषयाशक्तिवर्जिताय नमः वं विकल्पविरहिताय नमः वों विद्याप्रसादाय नमः वं विद्यामयाय नमः वं विनिद्राय नमः भों विमलचरित्राय नमः वों विद्यावेद्याय नमः वं विद्यानिधये नमः ॐ विद्यापतये नमः ॐ विरूपाक्षाय नमः ॐ वरदानदुरीनाय नमः ॐ समशत्रुमित्राय नमः ॐ सद्गुरवे नमः ॐ सर्वफलप्रदाय नमः ॐ सर्ववशात्मने नमः ॐ सर्वसर्वान्तरात्मने नमः वों सर्वसाक्षिणे नमः वों सर्वभूतान्तरस्थाय नमः सर्वतो भद्राय नमः वों सर्वात्मने नमः वों सर्वधराय नमः वं सर्वावगुणवर्जिताय नमः वं सर्वोपनिषत्पञ्जरकीराय नमः वों सर्वोपाधिविनिर्मुक्ताय नमः सर्वजगत्प्रसिद्धाय नमः ॐ सर्वशरण्याय नमः ॐ सर्वगताय नमः ॐ सर्वान्तरात्मने नमः ॐ सर्वातीताय नमः ं सर्वभूतादिवासाय नमः सर्वाधाराय नमः ॐ सर्वशक्तियुताय नमः ॐ सर्वतो सर्वतोमुखाय नमः ॐ सर्वरक्षाय नमः ॐ सर्वव्यापकाय नमः ॐ सर्वाध्यक्षाय नमः ॐ सर्वाधाराय नमः ॐ सर्वातीताय नमः ॐ सर्वारिष्टविनाशाय नमः ॐ सर्वान्तर्याय नमः ॐ सर्वनेत्राय नमः ॐ सर्वभोक्त्रे नमः ॐ सर्वमन्त्रवशीकरणाय नमः ॐ सर्वप्राणिमयाकाराय नमः ॐ सर्वं सहादाराय नमः ॐ सर्वव्यवहारातीताय नमः ॐ सर्वशरीरस्थायिने नमः ॐ सर्वप्राणिप्रेरकाय नमः ॐ सर्वदूतमित्राय नमः ॐ सर्वपूर्णाय नमः वं सर्वज्ञत्वादिगुणपरिवेष्टिताय नमः ॐ सर्वभूतात्मने नमः वं सर्वोपशान्तिसुखरसिकाय नमः ॐ सर्वेन्द्रियद्रष्ट्रे नमः ॐ सर्वज्ञाय नमः ॐ सर्वकर्त्रे नमः ॐ स्वजनकाय नमः ॐ सर्वप्रवर्तकाय नमः ॐ सर्वोन्नतादाय नमः ॐ सर्वगताय नमः ॐ सर्वजगत्प्रसिद्धाय नमः ॐ सर्वोपनिषत्साराय नमः ॐ सर्वगुरवे नमः